श्रीगुरुभ्यो नमः। हरि ओम। सुमुखौ सुंदरतरो सुनासो सुखचित्तनो सुराराधितपादाब्जो रमा नारायणो स्तुमः। लसतु श्रीमदानन्दतीर्थेन्दुर्नो हृदम्बरे यद्वचश्चन्द्रिका स्वान्तसन्तापं विनिकृन्तति। तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनं। श्रीगुरुभ्यो नमः। हरि ओम। परम पूज्यानां श्री श्री विश्वेशतीर्थ श्रीपादानाम् अनुग्रहेण षड्वर्षात् पूर्वम् आन्लैन् सरलकण्ठन संस्कृतमाध्यमेन संस्कृतपाठः प्रचालितः। तत्र अनेके छात्राः संस्कृतस्य अध्ययनं कृत्वा तदनन्तरं शास्त्राणामपि अध्ययनं कुर्वन्ति। तथैव रामायणस्य, मध्वविजयस्य, भागवतसारोद्धारस्य, संक्षेपरामायणस्य अध्ययनं कुर्वन्ति। तादृशाः छात्राः वर्षे एकवारम् एकत्र मिलित्वा गुरूणां सन्निधौ, आचार्याणां सन्निधौ अनुवादं कृत्वा भगवदनुग्रहं प्राप्नुयुः इति धिया एषा सभा, विश्वज्ञमोधिनी सभा इति सभा आयोज्यमाना वर्तते। पूर्वस्मिन् वर्षे ततः पूर्वस्मिन् वर्षे अन्यस्मिन् गृहे, अन्यस्य छात्रस्य गृहे एषा सभा आयोजिता आसीत्। अस्मिन् वर्षे इयं सभा अस्माकं शिष्यस्य नारायणराव महोदयस्य गृहे आयोजिता वर्तते। एषा सभा परमपूज्यानां श्री श्री विश्वेशतीर्थ श्रीपादानाम् अत्यन्तं प्रीतिभूता वर्तते इति धिया, तथैव श्रीमदाचार्याणां प्रीतिभूता, तथैव श्रीमन्नारायणस्यापि प्रीतिभूता वर्तते इति धिया अस्याः सभायाः विश्वज्ञ मोदिनी सभा, विश्वज्ञः नाम परमात्मा, विश्वज्ञः नाम श्रीमदाचार्याः, तथैव विश्वं ज्ञातुं ये अत्यन्तं प्रयत्नं कृतवन्तः तादृशाः भक्ताग्रेसराः श्री विश्वेशतीर्थ श्रीपादाः अपि विश्वज्ञाः। तादृशाणाम् आचार्याणां भगवतः अस्माकं गुरूणां प्रीतेः कारणीभूता एषा सभा भवेत् इति धिया अस्याः सभायाः विश्वज्ञ मोदिनी सभा इति नाम दत्ता वर्तते। तदस्यां सभायाम् अस्माकं शिष्याः नैकान् ग्रन्थान् अधीत्य अनुवादं कर्तुम् अत्र समागताः। तदस्यां सभायाम् अद्य अध्यक्षरूपेण समागताः अस्माकं मित्रवर्याः, तथैव विद्वत्तल्लजाः श्री विद्वान् भीमसेन गुत्तलाचार्याः समागताः। तादृशेभ्यः आचार्येभ्यः अस्मद्गुरुकुलपक्षतः स्वागतं व्याहरामि। एते च आचार्याः पूर्णप्रज्ञा विद्यापीठे 13 वर्षाणि अधीत्य परमपूज्यानां श्री श्री विश्वेशतीर्थ श्रीपादानां सन्निधौ श्रीमन्न्यायसुधामङ्गलं समापितवन्तः। विशेषतः समग्र श्रीमन्न्यायसुधा परीक्षां दत्वा प्रथमवारं पूर्णप्रज्ञ विद्यापीठे प्रथमवारं समग्र श्रीमन्न्यायसुधा परीक्षां दत्वा श्रीपादानाम् अनुग्रहं प्राप्तवन्तः। इदानीं तु समग्रसुधा परीक्षा बहु प्रचलति, परन्तु तदा केपि तादृशं साहसं न कुर्वन्ति स्म। तस्मिन् कालेपि साहसं कृत्वा वर्षद्वयम् अहर्निशम् अधीत्य पूर्णप्रज्ञ विद्यापीठे अनेकेषाम् आचार्याणां स्वामिपादानां सन्निधौ समग्रां श्रीमन्न्यायसुधां परीक्षां दत्वा अनुग्रहं, श्रीमदाचार्याणां भगवतः अनुग्रहं
टीकाकृत्पादानाम् अनुग्रहं प्राप्तवन्तः। तदनन्तरं विशेषतः इदानीं ये परीक्षां दास्यन्ति तादृशानां सर्वेषां छात्राणाम् अध्यापनं कृत्वा परीक्षायां यथा सिद्धाः भवेयुः तथा पाठप्रवचनादौ रताः विद्वत्तल्लजाः श्री भीमसेन गुत्तल आचार्याः तादृशाः आचार्याः अस्मत्प्रार्थनाम् अङ्गीकृत्य अस्याः सभायाः अध्यक्षस्थानम् अलङ्कर्तुम् अङ्गीकृताः। तादृशेभ्यः आचार्येभ्यः पुनः नारायणराव पक्षतः, नारायणराव कुटुम्बपक्षतः तथैव गुरुकुलपक्षतः च स्वागतं व्याहरामि। इदानीम् अद्य आन्लैन् माध्यमेन अनुवादः भवति। श्वः सर्वेपि साक्षात् समागत्य अनुवादं कुर्वन्ति। परमात्मनः श्रीकृष्णस्य प्रार्थनां कृत्वा इदानीं